ప్రయాసల తర్వాత మేము ఈ వీడియోలను మీ ముందుకు తీసుకువస్తున్నాము కార్యక్రమం మధ్యలో వచ్చే ఒకటి రెండు ప్రకటనలను దయచేసి స్కిప్ చేయకండి అదే మాకు ఆదాయం भज गोविंदम भज गोविंदम गोविंदम भज मूढ़मते संप्राप्ते सन्निहिते काले नहीं नहीं रक्षति दुःखिन करणे भज गोविंदम भज गोविंदम गोविंदम भज यल्लभसे निज कर्मोपातं वित्तं तेन विनोदय चित्तं भज गोविंदं भज गोविंदं गोविंदं भज मूढ़मते संप्राप्ते सन्निहिते काले नहीं नहीं रक्षति मनसी विचिन्तय वारं वारं भज गोविंदं भज गोविंदं गोविंदं भज मूढ़मते संप्राप्ते सन्निहिते काले नहि नहि रक्षति दुःखिन करणे नलिनी अतिशयच फलम् विद्धि व्याध्यभिमानग्रस्तम् लोकं शोकहतं च समस्तं भज गोविंदं भज गोविंदं गोविंदं भज मूढ़मते संप्राप्ते परिवारो रक्तः पश्चात् जीवति जर्जर देहे वार्तां कोऽपि न पृच्छति गेहे भज गोविंदं भज गोविंदं गोविंदं भज मूढ़मते संप्राप्ते सन्निहिते नहीं नहीं रक्षते दुःखिन करणे यावत् पवनो निवसति देहे तावत् पृच्छति कुशलं गेहे गतवति वायो देहापाये भार्या बिव्यति तस्मिन् काये क्रीडासक्तः तरुणस्तावत् तरुणीसक्तः वृद्धस्तावत् चिन्तासक्तः परमे ब्रह्मणि कोऽपि न सक्तः काते कान्ता कस्ते पुत्रः संसार
भूतायातः तत्त्वं चिन्तयत दिह भ्रात्वे निस्संगत्वं निस्संगत्वे निर्मोहत्वं निर्मोहत्वे निश्चलतत्वं निश्चलतत्वे जीवन्मुक्तिः वयसि विदित्वा दिनयौ मिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः काल क्रीडति गच्छत्यायुः तदपि न मुञ्चत्या सा वायुः का ते कान्ता धनगतचिन्ता वातुल किं तव नास्ति नियन्ता त्रिजगति सज्जन सङ्गतिरेका भवति भवान् भवतरणे नौका जटिलो मुण्डि लुञ्चित केशः काषायाम्बर बहुकृत वेषः पश्यन्नपि जन पश्यति मूढो उदर निमित्तं बहुत्कृत वेषः पिण्डम् अग्रे वह्निः पृष्ठे भानुः रात्रौ चुबुक समर्पित जानुः करतल भिक्षस्तरुतलवासः तदपि न मुञ्चत्यासपासः कुरुते गङ्गा सागर गमनं व्रतपरिपालय मधवादानं ज्ञानविहीनः सर्वमतेन मुक्तिं न भजति जन्मशतेन सुषगन्धिरतरुमूलनिवासः शय्याभूतलमजिनं वासः सर्वपरिग्रह भोगत्यागः कस्य सुखं न करोति विरागः योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते सैच्यं नन्दति नन्दति नन्दत्येव भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सकृदपि येन मुरारि समाच क्रियते तस्य यमेन न भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते संप्राप्ते सन्निहिते काले संप्राप्ते
रक्षति दृक्किं करणे भज गोविंद भज गोविंद मूढ़मते गोविंदम भज मूढ़मते संप्राप्ते सन्निहिते काले संप्राप्ते सन्निहिते काले नहि नहि रक्षते दृक्किं करणे नहि